गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। भवतु। इदमस्ति खलु नास्त्यसद्धेतुकम् असत् असद्धेतुकम् सच्च सद्धेतुकं नास्ति सद्धेतुकम् असत् कुतः। पश्यामः। परमार्थतस्तु न कस्यचित् केनचिदपि प्रकारेण कार्यकारणभावः उपपद्यते। एतावत्पर्यन्तं किमुक्तं जागृत्स्वप्नयोः कार्यकारणभूतयोः साम्यं प्रतिपादितं खलु। यथा स्वप्नः अनन्यवेद्यः वर्तते तथा जागृतमपि अनन्यवेद्यं कार्यकारणभूतयोः तयोः तुल्यता नियमात् इत्युक्तम्। इत्युक्त्वा वस्तुतः वास्तवदृष्ट्या तयोरपि कार्यकारणभावो नास्ति। जागृत्स्वप्नयोः कयोरपि कार्यकारणभावः लोके नास्ति परमार्थतः परमार्थदृष्ट्या। परमार्थतस्तु न कस्यचित् केनचिदपि प्रकारेण कार्यकारणभावः उपपद्यते। कथं नास्ति असद्धेतुकम्। असत् नाम शशविषाणादिः हेतुः कारणं यस्य असतः खकुसुमादेः तत् असद्धेतुकम् असन्न विद्यते। लोके तथा वर्तते वा? असतः असदुत्पद्यते इति। असत् नाम शशशृङ्गम्। शशशृङ्गात् अन्यत् असत् खपुष्पादिकं तदुत्पद्यते इति नास्ति खलु लोके। एवञ्च असतः असदुत्पत्तिः न सम्भवति। भवतु तर्हि एवं पश्यामः। नास्ति असद्धेतुकम् असत्। भवतु सद्धेतुकम् असद्वर्तते वा? असद्धेतुकम् असद् नास्ति सद्धेतुकम् असद्वर्तते वा इत्युक्तौ तथा सदपि घटादिवस्तु असद्धेतुकं शशविषाणादिकार्यं नास्ति। सत् असद्धेतुकं नाम सत्पदार्थः असत्सकाशान् न जायते। असतः सदुत्पत्तिः नैव भवति खलु। सच्च सच्च सद्धेतुकं नास्ति। सच्च पुनः सद्धेतुकं भवतु। असतः असदुत्पत्तिर्मास्तु असतः सदुत्पत्तिर्मास्तु सत एव सदुत्पत्तिर्भवतु इति चेत् तदपि न भवति। इदानीं सतः घटादि सकाशात् सतः घटात् पटस्य उत्पत्तिरस्ति वा? नास्ति खलु। अतः सतः सदुत्पत्तिरपि नास्ति। तदेव पश्यतु। तथा सदपि घटादि तथा च सच्च विद्यमानं घटादि विद्यमान घटादि वस्त्वन्तरकार्यं नास्ति। घटः घटान्तरकार्यमपि नास्ति। सत्कार्यं सत्कार्यम् असत् कुत एव सम्भवति। किञ्च अन्ततो गत्वा सतः असदुत्पद्यते असतः असतः असन्नोत्पद्यते असतः सन्नोत्पद्यते
सतः सदैव नोत्पद्यते तर्हि सतः असदुत्पत्तिः कुतः स्यात् तदपि न भवति। हम्म। आचार्य, पृच्छतु। तर्हि सत्कार्यवादः अभ्युगम्यते खलु, सतः सज्जायते इति। नाम सिद्धान्ते सत्कार्यवादाभ्युपगमः वर्तते, तर्हि इदानीं तदपि कुतः खण्ड्यते इति। हम्म। हा, वस्तुतः सत्कार्यवादः व्यावहारिकदृष्ट्यभिप्रायेण अङ्गीकृतः। अवगतं? नाम व्यावहारिकं किञ्चित् उत्पद्यते इत्यभ्युपगम्य अयं विचारः आगतः। वस्तुतः एतेषां तु अयं व्यावहारिकपक्षः नास्ति, सम्पूर्णपारमार्थिकः पक्षः। नाम अत्र सिद्धान्तलेशसङ्ग्रहे उक्तं खलु दृष्टिसृष्टिपक्षः इति। आम्। दृष्टि दृष्टिसृष्टिपक्षः उत्तमपक्षः। एतेषां तु भवतु दृष्टिसृष्टिपक्ष एव, एतेषां दृष्टिसृष्टिपक्ष एव। दृष्टिसृष्टिपक्षम् अवलम्ब्य अयं विचारः चलति इदानीं। तस्मिन् पक्षे कार्यकारणभावो वा किमपि नास्ति। यदा पश्यति तदा तत् उत्पद्यते, प्रातिभासिकं किञ्चित् दृश्यते तावदेव। तादृशः अयं पक्षः, नाम उत्तमसाधकानां पक्षः अयम्। नाम अस्य अध्ययनेन अस्माकं किं भवति, कदाचित् अस्माभिः तत् स्थानं गम्यते खलु, तादृश उत्तमाधिकारित्वं यदा अस्माभिः प्राप्यते तदा अधीतस्य अस्य उपयोगः तदा आगच्छति। इदानीमपि अस्य अध्ययनेन तादृश उत्तमस्थायिप्राप्तौ आनुकूल्यं कथञ्चित् अस्माकं सम्पद्यते कथञ्चित्। भवतु अवगतं खलु प्रश्नस्य? आम् आम्। अतः सम्भवति शक्यो न चान्य एवञ्च सतः असतः सदुत्पत्तिर्नास्ति, असतः सदुत्पत्तिर्नास्ति, सतः सदुत्पत्तिर्ना सतः सदुत्पत्तिर्नास्ति, सतः असदुत्पत्तिरपि नास्ति। एवञ्च प्रकारान्तरेण कार्यकारणभावः अत्र वक्तुं न शक्यते, सर्वं नास्ति इत्युक्तं। प्रकारान्तरेण कार्यकारणभावः एव न सम्भवति, येन पुनः अन्यः खण्डनीयः स्यात्। न च अन्यः कार्यकारणभावः सम्भवति शक्यो वा कल्पयितुम्। अतः विवेकिनां हम्म, हम्म, आ, विवेकिनाम् असिद्धः एव कार्यकारणभावः कस्यचित् अभिप्रायः। कस्यचित् अभिप्रायः नाम इदमपि स्वपक्षतया न प्रतिपादयन्ति एते, इदमपि कस्यचित् अभिप्रायः इति। यतः खण्डने प्रवेशः न कर्तव्यः इति एतेषां प्रतिज्ञा खलु, अतः अयमपि कस्यचित् अभिप्रायः, न तु मम, अहं साक्षात् एवं खण्डनं न करोमि इत्येव भवति। अनन्तरश्लोकः विपर्यासाद् यथा जाग्रत् अचिन्त्यान् भूतवत् स्पृशेत् तथा स्वप्ने विपर्यासात् धर्मांस्तत्रैव पश्यति। पुनरपि जागृत स्वप्नयोः असतोरपि कार्यकारणभावशङ्काम् अपनयन्नाह विपर्यासात् अविवेकतः यथा जागरिते अचिन्त्यान् भावान् अशक्यान् अचिन्तनीयान् स्पृशति रज्जुसर्पादीन् भूतवत् परमार्थवस्तुवत् स्पृशन्निव विकल्पयेत्। कश्चित् यथा तथा स्वप्ने विपर्यासात् हस्त्यादीन् धर्मान् पश्यन्निव विकल्पयति, तत्रैव पश्यति, न तु जागरितात् उत्पद्यमानान् इत्यर्थः, उत्पद्यमानात् इत्यर्थः भवति। कः अभिप्रायः इत्युक्तौ इदानीं जागृते स्वप्नयोः कार्यकारणभावः अस्ति इति एतावत्पर्यन्तम् उक्तं, पूर्वम् उक्तं खलु। कार्यकारणभावः वक्तव्यश्चेत् जागरिताद् वस्तुनः अथवा अथवा जागरणज्ञानात् स्वाप्नज्ञानस्य उत्पत्तिः, स्वाप्नस्य पदार्थस्य वा स्वाप्नज्ञानस्य वा उत्पत्तिः इति वक्तव्यं। तथा सति कार्यकारणभावः भवति। अत्र एते वदन्ति यथा जागरणे
रज्जुसर्पादिकं अयं पश्यति खलु विपर्यासात् विपर्यासात् नाम भ्रमात् अविवेकात् कश्चन पुरुषः अविवेकात् यथा अ, जाग्रत् अचिन्त्यान् भूतवत् स्पृशेत् अचिन्त्यान् अ, अ, नाम असत्स्वरूपान् मिथ्याभूतान् इति अचिन्त्यं नाम इदमस्ति नाम अशक्यनिरूपणम् अनिर्वचनीयम् इति एवञ्च अनिर्वाच्यान् नाम मिथ्याभूतान् यथा भूतवत् स्पृशति नाम सत्यं वस्तु इति विचिन्तयन् स्प्रष्टुं गच्छति स्वीकर्तुं गच्छति शुक्तिरजतादिकम् एवञ्च तत्र यथा जागरणे असत्यान् यथा स्पृशति नाम स्पृष्टमिव पश्यति यथा तद्वत् स्वप्नेपि हस्त्यादीन् कल्पितान् स्पृष्टवत् पश्यति तत्र यथा विपर्यासात् भ्रमः आगतः स्वप्नेपि विपर्यासात् अविवेकादेव भ्रमः आगतः उभयत्रापि एकमेव कारणं किमिति अविपर्यासः अविपर्यासः न विपर्यासः नाम अविवेकः अविवेकः एव तत्र अत्रापि सर्वत्र कारणम् एवञ्च जागरितस्वप्नयोः कार्यकारणभावः कोऽपि नास्ति तत्र तर्हि अविवेकस्य विपर्यासात् इत्युक्तं खलु एवञ्च अविवेकस्य कारणत्वम् अस्तु स्वप्नकारणत्वम् इति न वक्तव्यम् अविवेको नाम विवेकराहित्यं राहित्यं नाम अभावः खलु अभावस्य कारणत्वं नैव अङ्गीकर्तव्यम् इति सिद्धान्तः नास्ति नैयायिकातिरिक्ताः बहुशः एवमेव वदन्ति अभावस्य कारणत्वं नैव इच्छन्ति यतः अभावो नाम न कश्चन पदार्थः नास्ति इति यदुच्यते सः अभावः घटः नास्ति चेत् घटाभावः इत्युच्यते नाम सः कश्चन पदार्थो नास्ति घटो नास्ति इत्येव अभिप्रायः अभावस्य एवञ्च अस्य एतादृशस्य स्वरूपरहितस्य कार्यान्तर्जनकत्वं कथं स्यात् अतः अभावस्य कार्यजनकत्वं नास्ति एवञ्च अविवेकस्य अविवेकात् स्वप्नो जातः इत्यत्र अविवेकस्य नाम विवेकराहित्यस्य अभावस्य तज्जनकत्वं स्वप्नजनकत्वं न वक्तव्यम् एवञ्च अत्र कार्यकारणभावः लोके कोऽपि न प्रसिद्धः एकं निमेषम् इदं पुस्तकं सम्यक् नास्ति अन्यत् किञ्चित् स्वीकरिष्यामि तत्र दोषाः भान्ति बहवः तत्र माण्डूक्यकारिकाः बहुभिः न स्पृश्यन्ते खलु अतः तत्र शोधनादिकं किमपि न जातं बहु दोषाः सन्ति पुस्तकादिषु तत्रापि अलादशान्तिप्रकरणं कोऽपि न स्पृशति किमर्थम् आचार्य? किमर्थम् इति न नाम ग्रन्थबाहुल्यमस्ति खलु नाम महान् ग्रन्थः नाम 100 श्लोकाः सन्ति अतः जामिता पठितुं केवलं तावदेव न पठनीयमिति आम् किमपि नास्ति जामिता दोषात् न स्पृशन्ति केवलं अयं विषयः अन्यत्रापि अवगतः इदानीं पुनः पुनः श्लोकपठनेन अस्यैव विषयस्य पुनः नाम अत्र इतोपि अत्र उत्तमाधिकारिसम्बद्धविषयाः सन्ति ते एव विषयाः पौनःपुन्येन अत्र कथ्यन्ते एवञ्च मन्दमध्यमाधिकारिणाम् अस्मादृशां तैः विषयैः ज्ञातैः कः उपयोगः इति बहूनां तथा चिन्ता किन्तु तथा न कर्तव्यं पठनीयमेव अयं पाठ्यक्रमे वर्तते खलु अस्माकं पाठः जातः परीक्षादिकमपि जातं किन्तु बहवः न स्पृशन्ति केवलं तथा सामान्यतया आम् सत्यं सत्यं। भवतु आम् भवतु अनन्तरं श्लोकः उपलम्भात् समाचारात् अस्ति वस्तुत्ववादिनां जातिस्तु देशिता बुद्धैः अजातेः अजाते स्त्रसतां सदा यदि बुद्धैः अद्वैतवादिभिः जातिः देशिता उपदिष्टा
उपलम्भनम् उपलम्भः तस्मात् उपलब्धेः इत्यर्थः। समाचारात् वर्णाश्रमादि धर्म समाचरणाच्च ताभ्यां हेतुभ्यां अस्ति वस्तुत्ववादिनाम् अस्ति वस्तुभावः इत्येवं वदनशीलानां दृढग्रहवतां श्रद्धानानां मन्दविवेकिनाम् अर्थोपायत्वेन सा देशिता जातिः तां गृह्णन्तु तावत्। अवगतम्? उपलम्भात् समाचारात् अस्ति वस्तुत्ववादिनाम् जातिस्तु देशिता बुद्धैः जाते स्त्रसतां सदा। जातिः नाम अत्र उभयमपि स्वीकर्तव्यम्। इदानीं सद्यः अस्मिन् श्लोके जातिः नाम जन्म इति, द्वितीयं तु घटत्वादि जातिः, मनुष्यत्वादि जातिः, ब्राह्मणत्वादि जातिः इत्यादि जातिरपि अत्र ग्रहीतुं शक्यते। वस्तुतः जातेः स्त्रसतां नाम जातिरेव मास्तु इति वदन्ति वेदान्तिनः। तथापि बुद्धैः कैश्चन पण्डितैः वेदान्त विशारदैरेव जातिः उपदिश्यते। नाम वर्णाश्रमधर्माः इत्यादि विषये बहुधा तैः उपदेशादिकं दीयते। तत् कुतः? जातिरेव नास्ति खलु, जन्म नास्ति, जन्मैव नास्ति चेत् तत्र ब्राह्मणत्वादि जातिरेव नास्ति। किञ्च जातिरिति शरीरधर्मः न आत्मधर्मः इत्यपि कथयन्ति। तर्हि आत्मधर्मत्वाभावात् जात्याद्युपदेशः कुतः इति बहवः पृच्छन्ति। सत्यं, वस्तुतः नैव वर्तते, किन्तु यस्य इदम् अहं नास्मि, शरीरम् अहं नास्मि इति निश्चितः प्रत्ययः वर्तते, तस्य इयं कथा। नाम किमस्ति, वस्तुतः अहं देहः इति वा अहं शरीरम् इति वा कस्यचिदपि भ्रमो न भवति। कुतः? मम देहः, ममायं देहः इति प्रत्ययः वर्तते खलु। इदं शरीरं ममेदं शरीरम् इति वर्तते। अतः मम इति भेदग्रहणात् शरीरत्वेन रूपेण ऐक्यभ्रमः नोदेति। अवगतम्? नाम शरीरत्वेन रूपेण ममेदं शरीरम् इति भेदग्रहणसत्वात् भेदनिश्चयसत्वात् अहं शरीरम् इति शरीरत्वाकारेण अस्माकं भ्रमः नोदेति। किन्तु मनुष्यत्वाद्याकारेण स्थूलत्वाद्याकारेण तेन आकारेण अस्माकम् ऐक्यभ्रमः वर्तते। यतः भेदनिश्चयः नास्ति। इदानीम् अहं ब्राह्मणः, अहं मनुष्यः, अहं स्थूलः, अहं कृशः, अहं शुक्लः इत्यादिकं वर्तते खलु। अहं कृष्णः इति अवश्यम् अस्माकं अभेद अध्यवसायः, अभेदभ्रमः अस्माकं भवति। यतः तेन रूपेण अस्माकं भेदनिश्चयः न जातः। किञ्च देहात्मैक्यभ्रमः वर्तते, किन्तु मनुष्यत्वाद्याकारैः, न तु ब्राह्मणत्वाद्याकारेण, न तु देहत्वाद्याकारेण। मनुष्यत्व ब्राह्मणत्वाद्याकारैः ऐक्यभ्रमः वर्तते, देहत्वाकारेण तु नास्ति। भवतु। एवञ्च येषां देहात्मभ्रमः वर्तते तेषां तु जात्यपेक्षा वर्तते एव। तदेव पश्यतु, यापि बुद्धैः अद्वैतवादिभिः जातिः देशिता उपदेष्टा उपलम्भनम् उपलम्भा तस्मात् उपलब्धेः। नाम उपलभ्य इदमस्ति, इदं वदन्ति खलु, क्वचित् दृष्टं नाम क्वचित् व्यवहृतम् उपलभ्य अभ्युपगम्य उच्यते। नाम विद्यमानं नोच्यते, विद्यमाना जातिः तैः अद्वैतवादिभिः नोच्यते, किन्तु कैश्चित् अंगीकृता जातिः एतैः अभ्युपगम्यते। केवलम् उच्यते, उपदेशार्थं स्वीक्रियते। समाचारात्, समाचारो नाम वर्णाश्रम धर्म समाचारः, वर्णाश्रमादीनां धर्माणाम् अनुष्ठानम्। इदानीं तत्तद्वर्णाश्रमधर्मानुष्ठानेनैव खलु चित्तशुद्धिर्जायते, चित्तशुद्धिद्वारा श्रवणादिकं कर्तुं शक्यते। अतः तत्तद्वर्णाश्रमधर्मादिकं कर्तुं
जातिव्यवहारस्तु अपेक्षते तत्काले वर्णाश्रमादिकं सम्यक् अनुष्ठातुम् अपेक्षते एव तथा हम्म, हम्म। समाचारात् वर्णाश्रमादि धर्मसमाचरणाच्च ताभ्यां हेतुभ्याम् अस्ति वस्तुत्ववादिनाम् अस्ति वस्तुभावः इत्येवं वदनशीलानां दृढग्रहवतां श्रद्धानां मंदविवेकिनां अर्थोपायत्वेन सादेशिता जातिः नाम येषां वस्तुस्वभाववादिनां वस्तु वर्तते द्वैतं वर्तते इति द्वैतसत्यत्ववादिनां येषां जातिः प्रसिद्धा तां जातिमादाय मन्दि मन्द मन्द्रमध्यमविवेकिना मंदाधिकारिणः मध्यमाधिकारिणः ये सन्ति श्रद्धानाः तेषां प्रति अर्थोपायत्वेन उपायत्वेनैव जातेः उपदेशः आम् वेदान्ताभ्यासिनां तु स्वयमेव अजाद्वयात्मविषयः विवेकः भविष्यति श्वः भविष्यति वा? श्वः भानुवासरो वा वर्गो नास्ति वा? एकवारं तर्हि महाराजं पृच्छामि। पृच्छतु नाम अस्माकम् इतोपि नाम मम 8 दिनानि इति मम सूचितं तत्र मध्ये एकं दिनं गतं खलु अतः इतोपि दिनद्वयम् अवशिष्टं पृच्छन्तु एकवारं कथञ्चित् यावत् शक्यते तावत् पूरयामि अस्तु आचार्य पृच्छामि। एकं निमेषम् भवतु वेदान्ताभ्यासिनां तु स्वयमेव अजाद्वयात्मविषयः विवेकः भविष्यति न तु परमार्थबुद्ध्या तेः श्रोत्रियाः स्थूलबुद्धित्वात् अजातेः अजातिवस्तुनः सदा त्रस्यन्ति आत्मनाशं मन्यमानाः अविवेकिनः इत्यर्थः अभ्यासकाले तु एते अभ्यासकाले तु एतेषाम् अभ्यासकानाम् अवश्यं तत्र ते अविवेकात् जातिं स्थूलबुद्ध्या जातिं दृष्ट्वा तेन आत्मनाशं मन्यमानाः ते त्रस्यन्ति इति जातिः नाम अत्र उत्पत्तिः इति आत्मनः उत्पत्तिप्रणाशादिकं विचिन्त्य अविवेकात् ते त्रस्यन्ति इति अथवा एवमपि वक्तुं शक्यते ये अभ्यासकाले सन्ति ते जात्यादीन् आदाय ते भयं प्राप्नुवन्ति विवेकिनस्तु तथा भयं न प्राप्नुवन्ति इति अन्वयः कर्तुं शक्यते। भवतु अग्रिमश्लोकः अजाते स्त्रसतां तेषाम् उपलम्भाद् वियन्ति ये जातिदोषा न सेत्स्यन्ति दोषोऽप्यल्पो भविष्यति ये च एवम् उपलम्भात् समाचारात् अजातेः अजातिवस्तुनः त्रसन्तः अस्ति वस्तु इति अद्वयात् आत्मनः वियन्ति विरुद्धं यान्ति द्वैतं प्रतिपद्यन्ते इत्यर्थः। तेषाम् अजातेः त्रसतां श्रद्धानानां सन्मार्गावलम्बिनां
जातिदोषाः जात्युपलम्भकृताः दोषाः न सेत्स्यन्ति सिद्धिं नोपयास्यन्ति विवेकमार्गप्रवृत्तत्वात्। यद्यपि कश्चित् दोषः स्यात् सोऽपि अल्प एव भविष्यति सम्यक् दर्शन अप्रतिपत्तिहेतुकः इति। भवतु नाम एते अजातिमिच्छन्ति के अद्वैतात्मवादिनः अजातिमिच्छन्ति। ब्राह्मणत्वादिजातयः केऽपि न सन्ति, जातयः काः अपि न सन्ति इति वदन्ति, जन्म अपि नास्ति इत्यादिकं वदन्ति सम्यक्। किन्तु ये श्रद्धानाः सन्तः वैदिकाः वैदिकमार्गानुयायिनः ते अजातिं दृष्ट्वा त्रस्यन्ति, भयं प्राप्नुवन्ति। तेषां का गतिः इत्युक्तौ तत्र उच्यते ये च एवम् उपलम्भात् समाचारात् अजातेः अजातिवस्तुनः त्रसन्तः अस्ति वस्तु इति अद्वयात् आत्मनः विरुद्धं यन्ति, द्वैतं प्रतिपद्यन्ते। अद्वैतात्मवादात् विरुध्य द्वैतात्मवादं ये गृह्णन्ति तेषां नाम तेषां का गतिः इत्युक्तौ तेषाम् अजातेः त्रसताम् श्रद्धानानां सन्मार्गावलम्बिनां यद्यपि जातिमिच्छन्ति तथापि अविद्यमानां जातिं स्वीकृत्य सन्मार्गे एव गच्छन्ति। एवञ्च सन्मार्गावलम्बिनां जातिदोषाः जात्युपलम्भकृताः दोषाः न सेत्स्यन्ति। यद्यपि ते अविद्यमानामेव जातिम् आत्मनि उपदिश्यन्ति तथापि तेषां कोऽपि दोषः नागच्छति। कुतः नागच्छति? सन्मार्गे प्रवेशात्, विवेकमार्गप्रवृत्तत्वात्। यद्यपि कश्चित् दोषः स्यात् तेषां, कीदृशः दोषः भविष्यति तेषाम् इत्युक्तौ सम्यक् दर्शन अप्राप्तिहेतुकः। नाम तेषां सम्यक् ज्ञानं नोदेति। ये आत्मनः जातिमिच्छन्ति द्वैतम् अङ्गीकुर्वन्ति तेषाम् आत्मतत्त्वज्ञानं नोदेति। अतः आत्मतत्त्वज्ञान अप्राप्तिहेतुकः। आत्मतत्त्वज्ञानं न प्राप्तं चेत् यः दोषः भविष्यति संसारः स एव दोषः स्यात्। किन्तु अन्ये दोषाः तेषां न भविष्यन्ति। कुतः? ते समीचीने वैदिके मार्गे एव गच्छन्ति इति कृत्वा। अतः द्वैतवादिनामपि तावान् क्लेशो नास्ति, आत्मतत्त्वज्ञान प्राप्तिर्नास्ति इत्येव एकः दोषः। अतः सः ग्राह्यः, सः महान् इति चिन्त्यते चेत् अद्वैतवादे प्रवेशः कर्तव्यः। नास्ति मम आत्मतत्त्वज्ञानादिकं किमपि मास्तु इति विचिन्त्यते चेत् भवतु, नाम संसारे एव पतन्तु इत्यभिप्रायः। उपलम्भात् समाचारात् मायाहस्ति यथोच्यते उपलम्भात् समाचारात् अस्ति वस्तु तथोच्यते। ननु उपलम्भसमाचारयोः प्रमाणत्वात् अस्त्येव द्वैतं वस्तु न भवतु। कश्चन सः वादी आगत्य वदति, यः द्वैतम् अङ्गीकरोति, उपलम्भसमाचारयोः प्रमाणत्वात्, उपलम्भो नाम प्रत्यक्षं, समाचारो नाम शिष्टाचारः। इदानीं शिष्टाः बहवः जातिम् अनुरुध्यैव अनुष्ठानादिकं कुर्वन्ति खलु। इदानीम् अहं ब्राह्मणः इति विचिन्त्य ब्राह्मणकार्यादिकमेव करोति, राजसूयादिकं न करोति। यद्यदस्ति ब्राह्मणानां तदेव करोति, ज्योतिष तत् राजसूयादिकं न करोति। एवञ्च इदं सर्वं जातिं स्वीकृत्य जातिम् अभ्युपगम्य क्रियते खलु। एवञ्च पण्डिताः जातिम् अङ्गीकृत्य आचारादिकं कुर्वन्ति इति कृत्वा प्रत्यक्षप्रामाण्यात् शिष्टाचाराच्च अस्ति एव जातिः, अस्ति एव द्वैतम्, द्वैतप्रपञ्चः अस्ति एव, सत्यमेव इति चेत् न उपलम्भसमाचारयोः व्यभिचारात्, उपलम्भसमाचारयोः वस्तुसत्यत्व प्रमापकत्वं नास्ति। नाम एवं वक्तव्यं, विमतं वस्तु सत्यं
उपलम्भात् समाचारात् च आत्मवत् इति वक्तव्यम्। तत्र स्वाप्नादिपदार्थेषु अत्र व्यभिचारः वर्तते। स्वाप्नादिपदार्थेषु उपलम्भः समाचारः उभयमपि वर्तते, तथापि तस्य सत्यता कापि नास्ति खलु। तदेव उपलभ्यते हि माया हस्तीव हस्तिनमिव अत्र समाचरन्ति बन्धनारोहणादि हस्ति धर्मैः हस्ति इत्युच्यते असन्नपि यथा। माया हस्ति इत्युक्तौ ऐन्द्रजालिकः हस्ति नाम तदा तस्मिन् काले ऐन्द्रजालिकाः बहवः आसन्। मन्त्रपूर्वं तत्र मायामयं प्रपञ्चं सृजन्ति स्म तत्काले। एवञ्च मायामयं हस्तिनं दृष्ट्वा तत्र तत्र दर्शनं मायामयहस्तिनः दर्शनं यथावदेव भवति। यथा सत्यहस्ति भवति व्यावहारिकहस्ति, तद्वदेव मायाहस्तिनोपि दर्शनं भवति। तत्र समाचारोपि नाम तद्धर्माः अपि बन्धनादिकं सर्वमपि तथैव कुर्वन्ति। एवञ्च उपलम्भात् समाचारात् तदपि सत्यं भवतु न भवति खलु। असन्नपि यथा अस्ति इत्युच्यते माया हस्ति, तथैव उपलम्भात् समाचारात् द्वैतं भेदरूपम् अस्ति वस्तु इत्युच्यते। केवलम् उच्यते वाचारम्भणं विकारो नामधेयम् इतिवत्। तस्मात् न उपलम्भ समाचारौ द्वैतवस्तु सद्भावे हेतु भवतः इत्यभिप्रायः। एतयोः हेतुत्वं नास्ति। भवतु। अनन्तरं किमस्ति? जात्याभासं चलाभासं वस्त्वाभासं तथैव च अजाचलम् अवस्तुत्वं विज्ञानं शान्तमद्वयम्। महोदय पश्यन्तु किं पुनः परमार्थसद्वस्तु यदास्पदा जात्याद्यसद्बुद्धयः इत्याह। इदानीं सर्वमपि कल्पितम् इति एतावत्पर्यन्तम् उक्तम्। सर्वमपि कल्पितं चेत् किञ्चित् आस्पदं भवेत्। सद्रूपं किञ्चित् वस्तु सर्वेषां कल्पितानां धर्माणाम् आस्पदम् अधिष्ठानम् इत्युक्तं। भवतु तत् सद्रूपम् आस्पदं कीदृशम् इतोपि तस्य विवरणम् अपेक्षते। तस्य अधिष्ठानस्य विवरणम् अपेक्षते इति जिज्ञासायां वदति। जात्याभासं जात्याभासं नाम अजातिसत् जातिवत् आभासते इति जात्याभासं। तद्यथा देवदत्तो जायते इति। नाम जात्या आभासते जातिमान् इत्याभासते इति जात्याभासं। नाम अस्य आत्मनः जातिः जन्म वर्तते। यथा अजातोऽपि देवदत्तः देवदत्तो जातः इति जातत्वेन व्यवह्रियते, तज्जात्याभासम् इत्युच्यते। एवञ्च आत्मतत्त्वं कीदृशं वर्तते? जात्याभासं। द्वितीयं चलाभासं। चलाभासं नाम चलमिव आभासते इति। यथा स एव देवदत्तः गच्छति, अनुत्पन्नः देवदत्तः गच्छति इत्युच्यते। इदानीं वन्ध्यापुत्रः अनुत्पन्नः देवदत्तः कथं गच्छति कुत्रचित्? सः नैव वर्तते। तद्वत् आत्मापि इतस्ततः गच्छति। इदानीं जीवात्मा इतस्ततः अटति, स्वर्गादिलोकं गच्छति इत्यादि व्यवहारः वर्तते खलु। एवञ्च इदं चलाभासं चलेन कर्मणा आभासते, चलमस्ति इत्याभासते इति भवतु। अनन्तरं वस्त्वाभासं। वस्तु द्रव्यं धर्मि तद्वदाभासते इति वस्त्वाभासं। यथा स एव देवदत्तः गौरः दीर्घः इति। एवञ्च अयमपि आत्मा बहुधा व्यवह्रियते खलु तत्तद्धर्मवत्वेन। एवञ्च निर्धर्मकोऽपि आत्मा
तद्वत् धर्मवत्वेन व्यवह्रियते लोके। एवञ्च इदं किमुच्यते वस्त्वाभासम् इति। परमार्थतस्तु अजम् अचलम् अवस्तुत्वम् अद्रव्यञ्च किं तदेवं प्रकारं विज्ञानं विज्ञप्तिः जात्यादिरहितत्वात् शान्तम् अत एव अद्वयञ्च इत्यर्थः। अजम् अचलम् अवस्तु तत्सर्वं मिलित्वा अजाचलम् अवस्तु अजञ्च अचलञ्च अवस्तु च किम् अजाचल अवस्तु अजाचलावस्तु अजाचलम् अवस्तु किं तत् विज्ञानं शान्तम् अद्वयम्। विज्ञानं नाम ज्ञानस्वरूपं, शान्तं नाम सर्वक्लेशपरिहारेण यत् परिशिष्टं स्वरूपं तदेव शान्तम्। जात्यादिरहितत्वात् शान्तम्, कल्पितस्य सर्वस्यापि शान्तत्वात् शान्तम् अद्वयम् तत् इत्यर्थः भवति। एवं न जायते चित्तम् एवं धर्माः अजाः स्मृताः एवमेव विजानन्तः न पतन्ति विपर्यये। एवं यथोक्तेभ्यः हेतुभ्यः न जायते चित्तम्। एवञ्च किमपि न जायते इत्युक्तत्वात् चित्तमपि न जायते। एवं धर्माः आत्मनः अजाः स्मृताः ब्रह्मविद्भिः आत्मानः। धर्माः इत्युक्तौ पूर्वम् उक्तं खलु, परमात्मनः ब्रह्मणः धर्माः परिच्छिन्नात्मानः नाम जीवात्मानः, नाम परिच्छिन्नत्वेन कल्पिताः, भेदेन कल्पिताः ये आत्मानः धर्माः ते अपि अजाः इति ब्रह्मवादिभिः स्मृताः। धर्माः इति बहुवचनं देहादौ अनुविधायित्वात् अद्वयस्यैव उपचारतः। अद्वयस्यैव एकस्यैव आत्मनः देहाद्यनुविधानेन भेदम् अङ्गीकृत्य अभ्युपगम्य नाम कल्पितभेदं स्वीकृत्य बहुवचनप्रयोगः धर्माः आत्मानः इति। एवमेव यथोक्तं विज्ञानं जात्यादिरहितम् अद्वयम् आत्मतत्त्वं विजानतः त्यक्तबाह्यैषणाः पुनः न पतन्ति अविद्याध्वान्तसागरे विपर्यये। ये एतादृशम् अद्वितीयम् आत्मतत्त्वं विजानन्ति ते पुनः अविद्याध्वान्ते न पतन्ति, संसारकूपे न पतन्ति पुनः। तदुच्यते अत्र तत्र को मोहः कशोक एकत्वमनुपश्यतः। ईशावास्ये वर्तते तत्र को मोहः कशोक एकत्वमनुपश्यातः इति वर्तते। एकत्वमनुपश्यतः पुनः शोकमोहादिप्रसक्तिः संसारधर्माणां प्रसक्तिः कथं नैव भवति इत्यभिप्रायः भवति। अग्रे गच्छामः। ऋजुवक्रादिकाभासम् अलातस्पन्दितं यथा ग्रहणग्राहकाभासं विज्ञानस्पन्दितं यथा यथोक्तं परमार्थदर्शनं प्रपञ्चयन्नाह। पुनः परमार्थदर्शनस्यैव इतोपि किञ्चित् उपन्यासः। यथा हि लोके ऋजुवक्रादि प्रकाराभासम् अलातस्पन्दितं उल्काचलनं तथा ग्रहणग्राहकाभासं विषयीविषयाभासं किं तत् स्पन्दितमिव स्पन्दितम् अविद्यया न हि अचलस्य विज्ञानस्य स्पन्दनमस्ति अजाचलम् इति हि उक्तम्। किमस्ति अत्र साक्षात् अर्थं गृह्णातु। एवमस्ति, अत्र दृष्टान्तपूर्वकं विज्ञानस्य तत्त्वम् उच्यते। किमिति अलातशान्तिप्रकरण नाम निरूपणावसरे अस्माभिः चिन्तितं खलु। अलातचक्रम् इत्युक्तौ कस्यचित् उल्कायाः अग्निं नाम उल्कां स्थापयित्वा एवं क्रियते चेत् तत्र अग्निः सर्किल् अस्ति इति भाति खलु। एवञ्च
यथा वह्नौ ऋजुवक्रादीनाम् अविद्यमानानां भ्रान्तिः वर्तते, तद्वत् विज्ञानमपि नाम आत्मचैतन्यमपि अविद्यावशात् तथा अनेकथा अनेक आकारैः भाति। किन्तु वस्तुतः यथा अलातस्य वह्नेः ऋजुवक्रादिकं नास्ति, तथा आत्मन्यपि नास्ति, अविद्यया कल्पितमेव तत् केवलं। तत् पश्यतु, ऋजुवक्रादिका भासं अलातास्पदं यथा, अलातास्पदं ऋजुवक्राद्याभासं अलातेन अत्रापि स्पन्दितं, वस्तुतः तत् ऋजुवक्रादिकं तत्र नास्ति। एवमेव ग्रहणग्राहका भासम् आत्मचैतन्यमपि ग्रहणग्राहका भासं, नाम इदं गृह्यते, अहं गृह्णामि, इदं ग्रहणरूपं ज्ञानम् इति त्रिपुटी व्यपदेशः वर्तते। ग्राह्यं ग्राहकः ग्रहणम् इति तादृश त्रिपुट्या आभासते, वस्तुतः त्रिपुटी नास्ति। एवञ्च ग्रहणग्राहका भासं विज्ञानस्पन्दितं, विज्ञानेन स्पन्दितमिव, नाम विज्ञानरूपेण चलनं वर्तते तस्य इति अविद्यया भ्रममात्रं। नाम इदानीं घटज्ञानम् उत्पन्नं, पटज्ञानम् आगतम् इति तत्र उत्पत्त्यादिस्पन्दनं यथा वर्तते, यथा अनुभूयते, तद् भ्रममात्रं, वस्तुतः नास्ति इत्यभिप्रायः। अस्पन्दं अस्पन्दं अस्पन्दमानं अलातं अनाभासमजं यथा अस्पन्दमानं विज्ञानम् अनाभासम् अजं तथा इति यदस्माभिः चिन्तितं तस्यैव फलमुक्तं। पूर्वश्लोके दृष्टान्तः उक्तः, अस्य तत्र फलमुक्तं, तस्य फलम् अस्पन्दमानं अस्पन्दमानं स्पन्दनवर्जितं तदेव अलातं ऋज्वाद्याकारेण अजायमानम् अनाभासम् अजं यथा तत् पश्यतु। अलातं यथा अस्पन्दमानं, वस्तुतः स्पन्दवर्जितं, ऋज्वाद्याकारेण अजायमानं अनाभासम् अजं यथा, तथा अविद्यया स्पन्दमानम् अविद्योपरमे अस्पन्दमानं जात्याद्याकारेण अनाभासम् अजम् अचलं भविष्यति। अविद्यया तथा भाति, अविद्ययाः उपशान्तौ तत्तथा न भाति, सम्यग् उपलभ्यते इत्यभिप्रायः। अलाते स्पन्दमाने वै नाभासाः अन्यतो भुवः न ततोऽन्यत्र निस्पन्दान् नालातं प्रविशन्ति ते। किमस्ति, किञ्च तस्मिन्नेव अलाते स्पन्दमाने ऋजुवक्राद्याभासाः अलातात् अन्यः कुतश्चित् आगत्य अलाते नैव भवन्ति, नान्यतो भुवः न च तस्मिन् निस्पन्द अलातात् अन्यत्र निर्गताः, न च निस्पन्दम् अलातमेव प्रविशन्ति ते। किमस्ति, अलाते स्पन्दमाने वै नाभासा अन्यतो भुवः न ततोऽन्यत्र निस्पन्दात् नालातं प्रविशन्ति ते इति श्लोकः। इदानीं यदा अलातचक्रस्थले वस्तुतः अलाते ऋजुवक्रादिकं किमपि नास्ति, ते धर्माः अन्यत्र जाताः, नाम अयखण्डविशेषे वा अन्यत्र तादृशधर्माः जाताः अथवा भ्रमणे वा जाताः, कथञ्चित् भवतु। अन्यत्र उत्पद्यमानाः ऋजुवक्रादिक्रियाः अलातेन प्रविशन्ति, नाम अन्यत्र उत्पन्नाः ते, तत्रैव उत्पन्नाः तत्रैव उपशान्ताः भविष्यन्ति, तत्र उत्पन्नाः अलातेन आगच्छन्ति खलु। एवमेव नाम अत्र दृष्टान्तः उक्तः एतावत् पर्यन्तम्। अलाते स्पन्दमाने वै आभासाः अन्यतो भुवः, अन्यत्र उत्पन्नाः आभासाः अलातं न प्रविशन्ति ते, अन्यत्र निस्पन्दात् नाम अन्यत्रैव भवन्ति, अन्यत्रैव उपशान्ताः भवन्ति, निस्पन्दात् न प्रविशन्ति अलाते इति। अवगतः अयं विषयः?
न च तस्मात् निस्पन्दात् अन्यत्र निर्गताः भविष्यन्ति। न निर्गता अलातात्ते द्रव्यत्वाभावयोगतः विज्ञानेऽपि तथैव स्युः आभासस्य अविशेषतः। किंचन न निर्गताः अलातात्ते आभासाः गृहादिव। योगतः द्रव्यस्य भावः द्रव्यत्वं तदभावः द्रव्यत्वाभावः द्रव्यत्वाभावयोगतः द्रव्यत्वाभावयुक्तेः वस्तुत्वाभावादित्यर्थः। वस्तुनो हि प्रवेशादि संभवति न अवस्तुनः विज्ञानेऽपि जात्याद्याभासाः तथैव स्युः आभासस्य अविशेषतः तुल्यत्वात्। इदानीं अलाते अन्यत्र भूतानां धर्माणां नाम आभासादीनां प्रवेशो वा निर्गतिर्वा नास्ति। तदेव पश्यतु। अलाते ये ऋजुवक्रादिधर्माः आगच्छन्ति इति भ्रमः, ते वस्तुतः नागताः। यत एव नागताः अत एव न गच्छन्ति च। आगतस्यैव निर्गतिः स्यात्। किञ्च विद्यमानस्य धर्मस्य आगतिर्वा गतिर्वा भवेत्। इदं तु द्रव्यत्वाभावयोगतः इत्युक्तं। द्रव्यत्वाभावः, द्रव्यत्वं नाम वस्तुतत्वम् इति। द्रव्यत्वाभावयोगतः वस्तुतः अविद्यमानत्वात् असत्त्वात् इदं न प्रविशति न गच्छति च। एवञ्च असत्त्वादेव प्रवेश निसर्गादिकम् अत्र नास्ति। नाम अलाते कल्पितानां ऋजुवक्रादीनां धर्माणां प्रवेशो वा निर्गतिर्वा नास्ति इति। एवमेव आभासतुल्यत्वात् आत्मन्यपि जात्यादिविक्रियाः याः सन्ति तेषामपि आत्मनि प्रवेशः निर्गतिर्वा नैव भवति इति। इति अलातदृष्टान्तेन आत्मनोऽपि जात्यादिराहित्यम् अत्र प्रतिपादितं। भवतु अत्र स्थापयामः, मया अन्यत्र गन्तव्यमस्ति। एवं 50 श्लोकाः समाप्ताः, इतोपि अर्धम् अवशिष्टं। भवतु ते कथं वदन्तु। स्थापयामः।